नमो नः अत्रादिद्राक्षा दतिवल्लभास्य वन्दे गुरुश्री चरणारविन्द वन्दे गुरुश्री चरणारविन्द वन्दे गुरुश्री चरणारविन्द गुरुदेवा भयपादळ मंत्रपुष्पाञ्जलिः समर्पयामि नमो नमः परमेष्टिगुरुभ्यो नमः परात्परगुरुभ्यो नमः सर्वगुरुभ्यो नमो नमः गन्धपुष्पाख्यते नमो नमः गुरुदेवाय नमः बाह्यमुत्रा गच्छ यगच्छ यदिष्टत्राधिष्ठानं कुरुः मम पूजारुहाणं कुरुः गुरुदेवाय दन्ते आसनं नमः इदं नमो नमः गन्धोदराघ्रादस्य नित्यं दृष्टाकरीषणीय ईश्वरेश्वर भूतानां कामिह पहेस्य वनस्पतिवासोदिव्य गन्धार्यासिमनहरा गृह्यं सर्वदेवानां रूपयं च पुत्रह्यतः वृक्षणं वृक्षणं सुस्तावनं